अथ ज्वरादयः फणान्ता 51 परस्मै भाषाः। ज्वररोगे गडसेचने हेडवेष्टने वटभटपरिभाषणे नटनृतौ ष्टकप्रतिघाते चकतृप्तौ कखे हसने रगे शङ्कायां लगे संगे रगे लगे शगे ष्टगे संवरणे खगे नोच्यते अक अग कुटिलायां गतौ कण रण गतौ चण शण श्रण दाने च शण गतौ वित्यन्ये श्रथ श्लथ क्रथ क्लथ हिंसार्थाः चन च वनु च नोच्यते ज्वल दीप्तौ फल मल संचलने स्मृ आध्याने ध्री भये ड्री नये श्रा पाके मारणतोषनिशामनेषु ज्या कंपने चलिहि छदिर ऊर्जने जिह्वोन्मथने लडिहि मदी हर्षग्लेपनयोः ध्वना शब्दे दली वली स्खली रणि ध्वनि त्रपि क्षपयश्च इत्यन्ये स्वन अवतंसने घटादयो मितः चनी ज्रीश क्नसु रञ्जो अमन्ताश्च ज्वल ह्वल ह्मल नमाम् अनुपसर्गाद्वा ग्लास्ना वनुवमां च न कम्यमी च मां शमो अदर्शने यमो अपरिवेषणे स्खधिर् अवपरिभ्याञ्च फण गतौ वृत् घटादिर्गणः समाप्तः। अथैक आत्मनेभाषः राज्री दीप्तौ। अथ त्रय आत्मनेभाषाः टुभ्राज्री टुभ्राश्री टुभ्लाश्री दीप्तौ। अथ स्यमादयः शरत्यन्दाः 26 परस्मै भाषाः। स्यमु स्वन ध्वन शब्दे शम ष्टम आवैक्लव्ये ज्वल दीप्तौ चल कंपने जल घातने तल ट्वल वैक्लव्ये ष्टल स्थाने हल विलेखने नल गंधे बंधने इत्येके पल गतौ बल प्राणने धान्यावरोधे च पुल महत्वे कुल संस्थाने बंधुषु च शल हुल पत्लृ गतौ क्वथे निष्पाके पथे गतौ मथे विलोडने टुवम उद्गिरणे भ्रमु चलने क्षर संचलने। अथ द्वौ आत्मनेभाषौ शः मर्षणे रमु क्रीडायाम्। अथ षडादयः कसन्दाः 7 परस्मै भाषाः। शदृ विशरणगत्यवसादनेषु शदृ शातने कृश आह्वाने रोदने च कुच संपर्चन कौटिल्य प्रतिष्ठम्ब विलेखनेषु बुध अवगमने रुह बीजजन्मनि प्रादुर्भावे च कस गतौ वृत्। इति ज्वलत्यादिर्गणः समाप्यते। अथ हिक्कादयो गुहत्यन्दा 38 उभयतो भाषाः। हिक्क अव्यक्ते शब्दे अञ्चु गतौ याचने च अचु इत्येके अचि इत्यपरे तुयाच्रि याच्यायां रेट्रि परिभाषणे चते चदे याचने प्रोथ्रि पर्याप्तौ मिद्रि मेद्रि मेदाहिंसनयोः मिथ्रि मेथ्रि इत्येके मिध्रि मेध्रि संगमे च निद्रि नेद्रि कुत्सासन्निकर्षयोः श्रुधु मृधु उन्दने बुधिर्बोधने उबुन्दिर् निशामने वेन्द्रि गतिज्ञानचिन्ता निशामनवादितृग्रहणेषु वेन्द्रि इत्येके खनु अवदारणे चीव्रि आदानसंवरणयोः चायिरि पूजानिशामनयोः व्यय गतौ दाश्री दाने भेश्री भये गतावित्येके भ्रेश्री भ्लेश्री गतौ अस गति दीप्त्यादानेषु अश इत्येके स्पश बाधनस्पर्शनयोः लश कान्तौ चश भक्षणे छश हिंसायां झश आदानसंवरणयोः भ्रक्ष भ्लक्ष अदने भक्ष इत्येके प्लक्ष च दास्री दाने माहरी माने गुहु संवरणे। अथ अजन्दा श्रियादयो नयत्यन्दाः पञ्चोभयतो भाषाः। श्रिय सेवायां भ्रिय भरणे ह्रिय हरणे ध्रिय धारणे नीय प्रापणे। अथ धेटादयो ज्रयत्यन्दाः 46 परस्मै भाषाः। धेट्पाने ग्लै म्लै हर्षक्षये द्यै न्यक्करणे द्रै स्वप्ने ध्रै तृप्तौ ध्यै चिन्तायां रै शब्दे स्त्यै ष्ठ्यै शब्दसङ्घातयोः खै खदने क्षै जै शै क्षये कै गै शब्दे शै श्रै पाके पै ओ वै शोषणे ष्ठै वेष्टने श्नै वेष्टने शोभायाञ्च इत्येके दैप् शोधने पा पाने घ्रा गन्धोपादाने धुमा शब्दाग्निसंयोगयोः ष्ठा गतिनिवृत्तौ मना अभ्यासे दाण दाने ह्री कौटिल्ये स्व्री शब्दोपतापयोः स्म्री चिन्तायां व्री संवरणे श्री गतौ री गतिप्रापणयोः ग्री घ्री सेचने ध्री हूर्छने श्रु गतौ शु प्रसवैश्वर्ययोः श्रु श्रवणे ध्रु स्थैर्ये दु द्रु गतौ जी ज्री अभिभवे। अथ श्लिङ्गायो डीङन्दास् 23 आत्मने भाषाः। श्मिङ् ईषद्धसने गुङ् अव्यक्ते शब्दे गाङ् गतौ उङ् कुङ् खुङ् गुङ् घुङ् ङुङ् शब्दे क्रुङ् खुङ् ख्रुङ् ग्रुङ् घ्रुङ्। च इति आहुरन्ये। चिं ज्युं प्लुं प्लुं गतौ क्लुं इत्येके। रुं गतिरेषणयोः। धृं अवध्वंसने। मेङ् प्रणिधाने। देङ् रक्षणे। श्येङ् गतौ। प्येङ् वृद्धौ। त्रैङ् पालने। ऊं पवने। मूं बन्धने। डीं विहायसा गतौ। अथैकः परस्मैभाषाः। त्री प्लवनसन्दरणयोः। अथ गोपादयो हदत्यन्ता अष्टौ आत्मनेभाषाः। कुप गोपने। तिज निशाने। मान पूजायां। बद बन्धने। रभ राभस्य। दुलभस् प्राप्तौ। श्वञ्ज परिष्वङ्गे। हद पुरीषोत्सर्गे। इष्विदा। अथ इष्विदादयो मेहत्यन्ताः 15 परस्मैभाषाः। ईष्विदा अव्यक्ते शब्दे। स्कन्दिर्गतिशोषणयोः। यभ मैथुने। नम प्रौभत्वे शब्दे च। गम्लृ लृप्लृ गतौ। यम उपरमे। तप सन्तापे। त्यज हानौ। षञ्ज संगे। दृशि प्रेक्षणे। दश दशने। कृश विलेखने। दह भस्मीकरणे। मिह सेचने। अथैकः परस्मैभाषः। कित निवासे। रोगापनयने च। अथ द्वौ उभयतो भाषौ। दान खण्डने। शान तेजने। अथ पचादयो वहत्यन्ता नव उभयतो भाषाः। डुपचस् पाके। शच समवाये। भज सेवायां। रञ्ज रागे। शप आक्रोशे। त्विष दीप्तौ। यज देवपूजासङ्गतिकरण दानेषु। डुवप बीजसन्ताने छेदने च। वह प्रापणे। अथैकः परस्मैभाषः। वस निवासे। अथ वेयादयस्त्रय उभयतो भाषाः। मे तन्तुसन्ताने। व्यै संवरणे। ह्वे स्पर्धायां शब्दे च। अथ द्वौ परस्मैभाषौ। वद व्यक्तायां वाचि। टुओश्वि गतिवृद्ध्योः। वृत् इदं वृत्करणं यजादिगणस्यैव समाप्तिं द्योतयति, नैव भौवादिकस्य गणस्य। तेन आकृतिगणोऽयं भौवादिकः। अतो धातुपाठे अपठितेभ्यो अन्यघटपठितेभ्यश्च शब्विकरणस्य साधुत्वं ज्ञेयम्। तस्मात् अस्मात् वृत्करणात् यजादिर्गणः समाप्तः। अथ अदादिगणः। अथ द्वौ परस्मैभाषौ। अदभक्षणे। हन हिंसागत्योः। अथ चत्वार उभयतो भाषाः। द्विष अप्रीतौ। दुह प्रपूरणे। दिह उपचये। लिह आस्वादने। अथैक आत्मने भाषः। चक्षिं व्यक्तायां वाचि। अयं दर्शनेऽपि। अथेरादयः पृच्छन्ताः 13 आत्मने भाषाः। ईर गतौ कम्पने च। ईड स्तुतौ। ईश ऐश्वर्ये। आस उपवेशने। आङ्गः शासु इच्छायां वस आच्छादने कसि गतिशासनयोः कस इत्येके कश इत्यन्ये निसि चुम्बने निजि शुद्धौ शिजि अव्यक्ते शब्दे पिजि वर्णे प्रिजि इत्येके वृजि वर्जने पृचि सम्पर्चने। अथ द्वौ आत्मनेभाषौ शूङ् प्राणिगर्भविमोचने शीङ् स्वप्ने। अथ षट् परस्मैभाषाः यु मिश्रणामिश्रणे च नु स्तुतौ रु शब्दे टुक्षु शब्दे श्नु तेजने श्नु प्रस्रवणे। अथैक उभयतो भाषः ऊर्णुइ आच्छादने। अथ त्रयः परस्मैभाषाः द्यु अभिगमने पू शु प्रसवैश्वर्ययोः कु शब्दे ष्ट्वे स्तुतौ ब्रूइ व्यक्तायां वाचि। अथैकोनविंशतिः परस्मैभाषाः इन्तु आत्मनेभाषः इण् गतौ इङ् अध्ययने इक् स्मरणे वी गति व्याप्ति प्रजनकान्त्यसन खादनेषु या प्रापणे वा गतिगन्धनयोः भा दीप्तौ श्ना शौचे श्रा पाके द्रा कुत्सायां गतौ सा भक्षणे पा रक्षणे रा दाने ला आदाने दाप् लवणे ख्या प्रखतने प्रा पूरणे मा माने वच परिभाषणे। अथ चत्वारः परस्मैभाषाः विद ज्ञाने अस भुवि मृजूष शुद्धो रुधिर अश्रुविमोचने। अथैकः परस्मैभाषः ईश्वप शये। अथ सप्त परस्मैभाषाः श्वस प्राणने अन च जक्ष भक्षहसनयोः जाग्री निद्राक्षये दरिद्रा दुर्गतौ चकाश्री दीप्तौ शासु अनुशिष्टौ। अथ द्वौ आत्मनेभाषौ दीधीं दीप्तिदेवनयोः वेवीं वेतिनातुल्ये। अथ त्रयः परस्मैभाषाः शस शसि स्वप्ने वश कान्तौ चर्करीतञ्च। अथैक आत्मनेभाषः नुङ् अपनयने। इति लुग्विकरणा अदादयः। अथ ज्योत्यादिगणः। अथ त्रयः परस्मैभाषाः हु दानादनयोः आदाने चेत्येके इभी भये ह्री लज्जायाम्। अथैकः परस्मैभाषः प्री पालनपूरणयोः ह्रस्वान्तोऽयमित्येके दुभ्री धारणपोषणयोः। अथ द्वौ आत्मनेभाषौ मां माने शब्दे च वोहाङ् गतौ। अथैकः परस्मैभाषः ओहाक्त्यागे। अथ द्वौ उभयतो भाषौ दुदाय दाने दुधाय धारणपोषणयोः। अथ त्रय उभयतो भाषाः निजिर् शौचपोषणयोः विजिर् पृथग्भावे विशिर्वि व्याप्तौ। अथ आगणान्ताः परस्मैभाषाः छान्दसाश्च। 11। घ्री क्षरणदीप्त्योः, ह्री प्रसह्यकरणे, री श्री गतौ। भस भर्त्सनदीप्त्योः, की ज्ञाने, तुर त्वरणे, धिष शब्दे, धन धान्ये, जन जनने, गा स्तुतौ। छन्दसि वृत्त। इति श्लूविकरणा जुहोत्यादयः। अथ दिवादिर्गणः। अथ दिवादयः 26 परस्मैभाषाः। दिवु क्रीडा विजिगीषा व्यवहार द्युतिस्तुति मोद मद स्वप्न कान्तिगतिषु। शिवु तन्तुसन्ताने, श्रिवु गतिशोषणयोः, ष्ठिवु निरसने, श्नुसु अदने, आदानेत्येके अदर्शनेत्यपरे, श्नसु निरसने, क्नसु वर्णदीप्त्योः, विष दाहे, बकारादित्येके, प्लुष च, धृती गात्रविक्षेपे, त्रसी उद्वेगे, कुथ पूतिभावे, पुथ हिंसायां, गुध परिवेष्टने, क्षिप प्रेरणे, पुष्प विकसने, तिम तीम ष्टिम ष्टीम आर्द्रीभावे, व्रीड चोदने लज्जायाञ्च, इष गतौ, शः शुः चक्यर्थे, ज्रीष झ्रीष वयोहानौ। अथ द्वौ आत्मनेभाषौ। शूङ् प्राणिप्रसवे, धूङ् परितापे। अथ धीङ्गादय 11 आत्मनेभाषाः। दीङ् क्षये, डीङ् विहायसा गतौ, धीङ् आधारे, मीङ् हिंसायां, रीङ् श्रवणे, लीङ् श्लेषणे, व्रीङ् वृणोत्यर्थे। स्वादय ओदितः। पीङ् पाने, माङ् माने, ईङ् गतौ, प्रीङ् प्रीणने। अथ चत्वारः परस्मैभाषाः। शो तनूकरणे, छो छेदने, शो अन्तकर्मणि, दो अवखण्डने। अथ 15 आत्मनेभाषाः। जनी प्रादुर्भावे, दीपी दीप्तौ, पूरी आप्यायने, तूरी गतित्वरणहिंसनयोः, धूरी कूरी हिंसागत्योः, घूरी जूरी हिंसावयोहान्योः, शूरी हिंसास्तम्भनयोः, चूरी दाहे, तप ऐश्वर्ये, वावृतु वरणे, क्लिश उपतापे, काश्री दीप्तौ, वाश्री शब्दे। अथ द्वौ उभयतो भाषौ। मृष तितिक्षायां, ईशुचिर्भूतिभावे। अथ त्रय उभयतो भाषाः। नः बन्धने, रञ्ज रागे, शप आक्रोशे। अथ 11 आत्मनेभाषाः। पद गतौ, खिद दैन्ये, विद सत्तायां, बुध अवगमने, युध संप्रहारे, अनो रुध कामे, अण प्राणने, मन ज्ञाने, युज समाधौ, सृज विसर्गे, लिश अल्पीभावे।